शिवे सर्वाः प्रदाते शरण्ये जगम्बहे देवी नारायणे नमोस्तुते महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् इंद्रां जगन्पतीं लक्ष्मीं यादवेदो महामः सदादवेदो लक्ष्मीगणनगामिनीः यस्यां हिरण्यं वन्दे गङ्गामस्त्वं पुरुषानगम् अश्वपूर्वां प्रथमध्यानमस्तिनाथप्रबोधिनी श्रुतं देवी वासान्यसाद्धवन्ति श्रुतं लोके देवदुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्वेणस्य वां पुरुषे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तववृक्षोदबिल्वः तस्य बलां ज्येष्ठा लक्ष्मीर्नासदां जहम् अभूतिमसमृद्धिं च ईश्वरी भूं सर्वभूतान देवीं नाथरक्षं श्रुतं वासदमे कुले आत्रां पुष्करिणीं पुष्टिं वर्णां देवमालिनीं शूर्यां आर्द्रां यक्करिणीं यक्षे लक्ष्मी यादधेतो महावः ग्रां महावहमङ्गलमाङ्गल्ये शिवे सर्वाहर्तसारथे शरण्ये प्रदम्बहे देवी नारायणी नमोऽस्तुते नमस्तेऽस्तु महामाते श्रीपीठे सुरपूजिके शङ्खचक्रगदाः कस्ते महालक्ष्म्यं गरिहिते देवी आदिशक्तिमहेश्वरी यो विघ्ने योगसम्भूते महालक्ष्मी नमोऽस्तुते महालक्ष्मी नमोऽस्तुते आद्यं गगान्तं आदित्यवर्णं नमसस्तुभाते सर्वाणि रूपाणि विविक्षदीरः नामानि कथानि पठनकथास्त्रेः काकान्यभन्धाधनादविघ्नवेः यज्ञेन लिखमपि धन्दासवती यो देवानां पुरोहितः पूर्वो देवेभ्युधातः नमो रुषा च ब्राह्मणे रुषं ब्राह्मणं धननन्दः तस्य देवासन्नोर्ध्यात्तं हे इत्थं वनिधान प्रधन्यसातिने नमो मदम्बै श्रवणाद भूर्महे शमे कामं कामकामादभ्यो हे कामेश्वरो वै श्रवणो दधात कुबेराद वै श्रवणादामकार च धनवः सर्वध्याब्धि सर्वस्वशुद्धे सर्वमेव धेनाः महादेवी च विद्महे विष्णुभक्ति च धीमहि तन्नो लक्ष्मी प्रचोदयात् महादेवी च विद्महे विष्णुभक्ति च धीमहि तन्नो लक्ष्मी प्रचोदयात्